Hari Om Namaha. So there are subtitles available for this video. Please enable them before watching this. Eka Sabha Rajasabha Kaschana Sandeshaha Sabham Agataha Sandeshe Mahan Panditaha Kaschana Rajyam Agamishyati Deshasya Pandityam Darshayitum राज्यपक्षतः कोऽपि समर्थः पंडितः कोऽपिदः तेन सह वाग्विवादं कर्तुं शक्नुयात् इति। सभायां सर्वे अपि जानन्ति आगमिष्यन् पंडितः गर्वितः इति। राजा एकं मन्त्रिणम् आहूय उक्तवान् यत् भवान् अस्माकं राज्ये कः समर्थः पंडितः विवादार्थं सिद्धः इति सूचयतु। सः मन्त्री बुद्धिमान् अस्ति। सभायाः अनन्तरं सः मन्त्री सुदीर्घं चिन्तयित्वा मूढजनम् एकं चित्वा तस्य मूढस्य गृहं गत्वा तं मूढम् उक्तवान्, तव कार्यमेकमस्ति, कर्तुं सिद्धः वा इति। सः मूढः उक्तवान्, आम्, किं करणीयं भवतः कृते इति। मन्त्री उक्तवान्, यदा अहं वदामि तदा गुरुवेषं धृत्वा तत्र सभाम् आगत्य मौनं स्थातव्यम् इति। मूढः किमर्थम् इति अजानन्नपि अङ्गीकृतवान्। कालः आगतः, यस्मिन् पण्डितः राज्यम् आगतः। सभायां पण्डितसत्कारः कृतः। पण्डितः विवादार्थं सिद्धः। राजा बुद्धिमन्तं मन्त्रिणं पृष्टवान्, अस्माकं राज्यपक्षतः विवादार्थं कः सिद्धः इति। मन्त्री गुरुवेषं धृतवन्तं मूढजनं सभां प्रवेशयित्वा तस्य मूढजनस्य प्रस्तावं कृतवान् यत् एषः महान् ज्ञानवान् गुरुश्च, अस्य वर्यस्य नाम मौनगुरुः, एषः अस्मिन् विवादे भागं वहति इति। तथैव एषः महाव्रताचरणे अस्ति इति कारणेन एकमपि पदं न वदेत्, परन्तु उत्तरं तु शारीरिकचेष्टया दद्यात् इति। सभायाः मध्ये मौनेन मौनगुरुः, पुरतः प्रश्नं प्रष्टुं सिद्धः पण्डितः, तौ परितः राजा, मन्त्रिणः, विद्वांसः, अन्ये सदस्याः। पण्डितः उक्तवान्, अहं 5 एव प्रश्नान् पृच्छामि, तेषाम् उत्तरप्रापणे अहं निर्गच्छामि इति। प्रथमः प्रश्नः पृष्टः पण्डितेन, ज्ञानवतां पण्डितानां बुद्धिमतां कोविदानां लक्षणं किम् इति। प्रश्नं श्रुत्वा किं कर्तव्यम् इति अजानन् विद्याविहीनः सः मौनगुरुः सभायाः सम्मुखीकरणे नीचताम् अनुभूय शान्तवदनेन अधोमुखः अभवत्। पण्डितः किमपि अनुक्त्वा झटिति द्वितीयं प्रश्नं पृष्टवान्, सन्तोषेण जीवनं व्यापयितुं किं करणीयम् इति। अधोमुखः मौनगुरुः मन्दम् उपरि दृष्टवान्। तत्र कानिचन रन्ध्राणि आसन्। रन्ध्रैः सूर्यकिरणाः अन्तः प्रवहन्ति स्म। सः कालहननार्थं रन्ध्राणां गणनां मनसि करोति स्म। सभा तं दृष्ट्वा उपरि दृष्टवती। पण्डितः अपि दृष्ट्वा तृतीयं प्रश्नं पृष्टवान्, भूगोलस्य भूगर्भे किम् अस्ति इति। मौनगुरुः सभायाः भीत्या स्विन्नः, ततः अङ्गुलीभिः ललाटस्वेदं मार्जितवान्। द्रुतश्वासोऽपि जातः तस्य। पण्डितः पुनः चतुर्थं प्रश्नं पृष्टवान्, कर्म किम्, कर्मणः लक्षणं किम् इति।
स्विन्नः भीतः मौनगुरुः जलं पिपासुः सः जलं पातुं तस्य पुरतः विद्यमानां कूपीं स्पृष्टवान्। सभायां सर्वे तं पश्यन्ति इति दृष्ट्वा भीत्या जलं मास्तु इति मत्वा जलकूपीं दूरे स्थापितवान्। पण्डितः अग्रे विना विलम्बं पञ्चमं प्रश्नं पृष्टवान्। ब्रह्म किम् इति। तूष्णीं भवितुम् अशक्नुवन् सः मौनगुरुः सभां दृष्ट्वा नेत्रं निमील्य उपविष्टवान्। पण्डितः उत्थाय निर्गन्तुं सिद्धः बभूव। विस्मितायां जिज्ञासौ सभायां राजा पण्डितं निवेदितवान्, किमभवत् विव्रियताम् इति। पण्डितः उक्तवान्, अहं सर्वाणि उत्तराणि सम्यक् प्राप्तवान्। एषः मौनगुरुः ज्ञानवान् इति उक्त्वा विवरणम् आरब्धवान्। पण्डितानां लक्षणं किमिति प्रथमे प्रश्ने सः मौनगुरुः अधोमुखः भूत्वा बहु ज्ञात्वा अपि किमपि अजानन् इव विनयशीलः भवेत् पण्डितः इति दर्शितवान्। सन्तोषेण जीवनं व्यापयितुं किं करणीयम् इति द्वितीये प्रश्ने सः मौनगुरुः उपरि दृष्ट्वा सूर्यकिरणदर्शनेन अस्माकं मनः चिन्तनं सर्वदा वर्तमानकाले एव भवतु, न तु भूतकाले न तु भविष्यत्काले इति सूचितवान्। यतः सूर्यः समयसूचकः, कालसूचकः। भूगर्भे किमस्ति इति तृतीये प्रश्ने सः मौनगुरुः अङ्गुल्या स्वेदमार्जनं द्रुतश्वासं कृत्वा भूगर्भः ज्वलदुग्रः भवति इति दर्शितवान्। कर्म किं, कर्मणः लक्षणं किम् इति चतुर्थे प्रश्ने सः मौनगुरुः कर्म तरङ्गवत् परकर्मसर्जकम् इति दर्शयितुं जलकूपीं कम्पयित्वा जलतरङ्गं दर्शितवान्। ब्रह्म किम् इति अन्तिमपञ्चमे प्रश्ने सः मौनगुरुः ब्रह्म बहिः द्रष्टुं न शक्यते, आत्मना आत्मैव ब्रह्मानुभवेत् इति दर्शयितुं सभां दृष्ट्वा नेत्रनिमीलनं कृतवान्। एवं पण्डितः उक्त्वा निर्गतवान्। अनया कथया एकं ज्ञायते यत् मौनमपि कदाचित् सहकारं करोति। तदपि मूढस्य तु पण्डितसङ्घे विद्याहीनतायाः आवरणमपि भूत्वा तं मूढं रक्षति। इयमेव नीतिः नीतिशतके दृश्यते। नीतिशतकस्य 7मः श्लोकः। स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं चादनमज्ञतायाः विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानां। पुनः स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं चादनम् अज्ञतायाः विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानां। पदच्छेदः, अन्वयः, अर्थः। विधात्रा अपण्डितानाम्, अज्ञतायाः, छादनं, स्वायत्तं, एकान्तगुणं, मौनं, विनिर्मितं, विशेषतः सर्वविदां समाजे विभूषणम्। अर्थः विधात्रा विधातृ प्रातिपदिकम्, अर्थः ब्रह्मन् ब्रह्मा इति अर्थः। दि क्रियेटर् इन् तृतीया एकवचनं विधात्रा ब्रह्मणा इति अर्थः। अपण्डितानाम्, अपण्डितः मूर्खः मूढः विद्याहीनः अपण्डितः। अपण्डितानां षष्ठी बहुवचनं मूर्खाणाम् इति अर्थः। आफ् दि फूल् पीपल्। अज्ञतायाः, अज्ञः
मूढः, अज्ञस्य भावः अज्ञता, मूढस्य भावः मूढता, अज्ञतायाः षष्ठी एकवचनं मूढतायाः, of the fullness. छादनं जवनिका, a curtain or a cover, dosha avarakam, a cover for mistake or false. छादनम is in द्वितीया विभक्ति. स्वायत्तं, स्व आयत्तं, आत्माधीनम, आत्मा आधीनम, one which belongs to the self or one which is under the control of the self. एकांत गुणम, एत्र एकांत गुणम is a द्वितीया एकवचन form and it means atyanta hitakari. The ultimate purpose is to help. मौनम द्वितीया एकवचनान्तं रूपम मुनेः भावः मौनम and it means मूक भावः. In English it means silence. विनिर्मितं कृतं निर्मितम् इति अर्थः. It is made. And विशेषतः असाधारण्येन especially. सर्वविदां सर्वं विदन्ति इति सर्ववित्. सर्वं नाम बहु, विदन्ति जानन्ति, बहु जानन्ति इति सर्ववित्. It means one who knows a lot. So सर्वविद् means पंडितः. सर्वविदां षष्ठी बहुवचनं, पंडितानां of those who know a lot. समाजे संघे in the assembly. विभूषणम् अलङ्कारः and ornament. So the meaning is vidhatra vinirmitam, by the creator it is made. What? Maunam vinirmitam, the silence is created by the creator. So what kind of silence it is? It's a chadanam, it's a cover for ajnatayaha. It's a cover for foolness of fool people, apanditana. So the creator created this silence which covers the foolness of the fool people, and the silence is swayattam. It is naturally present in the self, and ekanta gunam, and its purpose is to only help. So such a silent he created to cover the foolness of fools. And visheshataha, especially sarvavidam samaje, in the assembly of the learned people, vibhushanam is an ornament. It is an ornament in the assembly of a learned people especially. So punaha shlokaha. स्वायत्तम् एकान्तगुणं विधात्रा विनिर्मितं चादनम् अज्ञतायाः विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानाम्. English meaning: the creator has made the silent as the curtain for hiding the ignorance of the foolish. This silence is under their control and ends only in their good. This silence is especially an ornament in an assembly of those who know a lot. स्वायत्तमेकान्तगुणं विधात्रा विनिर्मितं चादनम् अज्ञतायाः विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानाम्. Hope you enjoyed watching this video. Please drop in your comments, and your comments, likes, shares are my motivation. धन्यवादः.